नमस्ते स्तु महामाये श्रीपीडे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु दे। नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोस्तु दे सर्वज्ञे सर्ववरदे सर्वभयङ्गरी सर्वदुःखहरे देवी महालक्ष्मी नमोस्तु दे सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु दे आद्यन्तरे हि दे देवी आदिशक्ति महेश्वरी योगजे योगसंभूदे महालक्ष्मी नमोस्तु दे स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरे महापापहरे देवी महालक्ष्मी नमोस्तु दे दे देवी परब्रह्मस्वरूपिणी परमेशी जगन्मादा महालक्ष्मी नमोऽस्तु दे श्वेताम्बरधरे देवी नानालङ्कारभूषिदे जगस्तिदे जगन्मादा महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टगं स्तोत्रं यः पडेर्भक्तिमा नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पडे नित्यं महापापविनाशनम् दिकालं यप्पडे नित्यं धनधान्यं समन्निदा त्रिकालं यप्पडे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाशुभा श्रीमहालक्ष्म्याष्टगस्तोत्रं सम्पूर्णम्